श्रीगणेशाय नमः। नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तासहस्रत्यमयः कामार्थसिद्धे प्रथमकुतुण्डं चेकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमिकटमेव च सप्तमं विघ्नराजेन्द्रं धृढतथाश्रमं नवमं भालचन्द्रं च दशमं त्रिनायकम् एकादशं गणपति द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्ध्या पठनान् रुचिविघ्नं भयङ्करसरसिद्धिकरं प्रभो विद्यार्थिलभते विद्याधनातिलभते धनं पुत्रार्थिलभते पुत्रान् मोक्षार्थिलभते गतिं जपे गणपति स्तोत्रं षड्भरमासाप्रणवे संवत्सरसिद्धिश्च लभते नात्र संशया अष्टब्राह्मणेभ्यश्च लिखित्वा समर्पयत् तस्य विद्याभैः गणेशस्य प्रसादः इति श्रीनारायणपुराणे सङ्कटनाशनामस्य गणपतिस्तोत्रं सम्पूर्णं। श्रीगणेशाय नमः। नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तासहस्रत्यमयः कामार्थसिद्धे प्रथमकुतुण्डं चेकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमिकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं त्रिनायकम् एकादशं गणपति द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्ध्या पठनान् रुचिविघ्नं भयङ्करसरसिद्धिकरं प्रभो विद्यार्थिलभते विद्याधनातिलभते धनं पुत्रार्थिलभते पुत्रान् मोक्षार्थिलभते गतिं जपे गणपति स्तोत्रं षड्भरमासप्रणवे संवत्सरसिद्धिश्च लभते नात्र संशया अष्टब्राह्मणेभ्यश्च लिखित्वा समर्पयत् तस्य विद्याभैः गणेशस्य प्रसादिता इति श्रीनारायणपुराणे सङ्कटनाशनामस्य गणपतिस्तोत्रं सम्पूर्णं। श्रीगणेशाय नमः। नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तासहस्रत्यमयः कामार्थसिद्धे प्रथमकुतुण्डं चेकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं त्रिनायकम् एकादशं गणपति द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्ध्या पठनान् रुचिविघ्नं भयङ्करसरसिद्धिकरं प्रभो विद्यार्थिलभते विद्याधनातिलभते धनं पुत्रार्थिलभते पुत्रान् मोक्षार्थिलभते गतिं जपे गणपतिस्तोत्रं षड्भरमासप्रणवे संवत्सरसिद्धिश्च लभते नात्र संशयः अष्टब्राह्मणेभ्यश्च लिखित्वा समर्पयत् तस्य विद्याभैः गणेशस्य प्रसादः इति श्रीनारायणपुराणे सङ्कटनाशनामस्य गणपतिस्तोत्रं सम्पूर्णं। श्रीगणेशाय नमः। नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तासहस्रत्यमयः कामार्थसिद्धे प्रथमकुतुण्डं चेकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धृढतथाष्टमं नवमं भालचन्द्रं च दशमं त्रिनायकम् एकादशं गणपति द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्ध्या पठनान् न च विघ्नं भयङ्करसरसिद्धिकरं प्रभो विद्यार्थिलभते विद्याधनातिलभते धनं पुत्रार्थिलभते पुत्रान् मोक्षार्थिलभते गतिं जपे गणपतिस्तोत्रं षड्भरमासप्रणवे संवत्सरसिद्धिश्च लभते नात्र संशयः अष्टब्राह्मणेभ्यश्च लिखित्वा समर्पयत् तस्य विद्याभैः गणेशस्य प्रसादः इति श्रीनारायणपुराणे सङ्कटनाशनं श्रीगणपतिस्तोत्रं सम्पूर्णं। श्रीगणेशाय नमः। नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तासहस्रत्यमयः कामार्थसिद्धे प्रथमकुतुण्डं चेकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं त्रिनायकम् एकादशं गणपति द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्ध्या पठनान् रुचिविघ्नं भयङ्करसरसिद्धिकरं प्रभो विद्यार्थिलभते विद्याधनातिलभते धनं पुत्रार्थिलभते पुत्रान् मोक्षार्थिलभते गतिं जपे गणपतिस्तोत्रं षड्भरमासप्रणवे संवत्सरसिद्धिश्च लभते नात्र संशयाष्टब्राह्मणेभ्यश्च लिखित्वा समर्पयत् तस्य विद्याभैः गणेशस्य प्रसादः इति श्रीनारायणपुराणे सङ्कटनाशनामं श्रीगणपतिस्तोत्रं सम्पूर्णम्। श्रीगणेशाय।